दुर्गे देवी नारायणि नमोऽस्तु ते। अस्य श्रीललितासहस्रनामस्तोत्रमालामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः, अनुष्टुप् छन्दः, श्रीललिता परमेश्वरी देवता, श्रीमद्वाग्भवकूटेति बीजं, मध्यकूटेति शक्तिः, शक्तिकूटेति कीलकम्। श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्धिद्वारा चिन्तितफलावाप्त्यर्थे जपे विनियोगः। ध्यानम्। सिन्दूरारुणविग्रहा त्रिनयना माणिक्यमौलिस्फुरत्तारानायकशेखरा स्मितमुखी मामीनवक्षोरुहा पाणिभ्यामलिपूर्णरक्तचषकं रक्तोत्पलं बिभ्रती सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत्परां।